कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूलः कर्तव्यं दैवमाह्निकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूलः कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा। उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा। उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनि स्थितजनप्रियदानशीले श्री वेङ्कटेशदयिते तव सुप्रभातम्। मातः समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते। श्रीस्वामिनि स्थितजनप्रियदानशीले श्री वेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले। विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथदयिते दयानिधे। अत्यादिसप्तर्षयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुम् प्रपन्नाः। शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाब्जभवषण्मुखवासवाद्याः त्रैविक्रमादिचरितम् विबुधा स्तुवन्ति। भाषापतिः पठति वासरशुद्धिमारात्। शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूकध्रुवादिसुमनहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः। शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्थाः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथ केलिशुकाः पठन्ति। शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्मनया विपञ्च्या गायत्यनन्तचरितम् तव नारदोऽपि। भाषा समग्रमसकृत्करताररम्यम्। शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः। शेषाद्रिशेखरविभो तव सुप्रभातम्। योषागणेन वरदद्धिविमध्यमाने घोषालयेषुदधिमन्थनतीव्रघोषाः रोषात्कलिम् विदधते ककुभश्च गुम्भाः। शेषाद्रिशेखरविभो तव सुप्रभातम्। पद्मे समित्रशतपत्रगतालिवर्गाः हर्तुम् श्रियम् कुवलयस्य निजाङ्गलक्ष्म्या। भेरीनिनादमिव बिभ्रति तीव्रनादम्। शेषाद्रिशेखरविभो। निजघर विभो तव सुप्रभातम्। श्रीमन्न।